चिंत कर्मेण आगछति स्थानीभूत तद्वृत्तिधर्म निमित्त के कर्तव्य प्रथम द्वितीय से समन्वय क्रियते चेत् तदनन्तरम् स्थान्यवयवः स्थान्यवयवभूतो योल् तद्वृत्तिधर्म निमित्तके कार्ये कर्तव्ये आदेशो न स्थानिवतो इति अत्र प्रदीव्या इत्यत्र द्विविधातोः क्त्वापरिचये समानकर्तृकयोः पूर्वकाले समानकर्तृकयोर्धात्वर्थयोः पूर्वकाले विद्यमानात् धातोः क्त्वास्यात् इति क्त्वापरिचये दिवुत्वा इत्यवस्थायां तस्य स्थाने समासेन पूर्वे उक्तो ल्यपु इत्यनेन ल्यपि दिवुया प्रायित अस्ति चेदेव ल्यपु भवति अन्यथा न भवति प्रदीवुया इति स्थिते दीर्घे प्रदीव्या इति रूपम् इदानीं हलिच रेहवान्तस्य धातोरुपधायायिको दीर्घस्य त्वाप्रत्ययं कृत्वा क्वान्तेन समासः हलि च रेहवान्तस्य धातोरुपधाय इको दीर्घस्य धलि इति दिव् धातुः किल वान्तः किल न न इदानीम् अहं किमर्थं कथयामि इत्युक्ते रेहवान्तस्य इति अस्ति किल तत्रापि एवञ्च इदानीम् आदेशः या आदेशस्य स्थानी कृत्वा स्थान्यवयवः अल् तकारः स्थान्यवयवाल्वृत्तिधर्मः वल्त्वं तन्निमित्तके का तन्निमित्तकं कार्यम् आर्धातुकस्येड्वलादेः इत्यनेन इडागमात्मकं कार्यं तस्मिन् कर्तव्ये आदेशो न स्थानिवत् अतः स्थानिवद्भावाभावात् इडागमो न भवति इति उदाहरणं दत्तं सरिपले वल्त्वं कारमात्रवृत्तिधर्मः अपेक्षते वा तद्वृत्तिधर्मः इति चेत् वल्त्वं वर्तते स्थान्यवयवाल्वृत्तिधर्मनिमित्तके स्थान्यवयवः तकारः स्थानीभूतो योल् तत्सम्बन्धी च योल् तद्वृत्तिधर्मनिमित्तके इति अस्ति भाष्ये तद्वृत्तिर्यो धर्मः वल्तरूपो धर्मः तद्घटितस्य यो धर्मः बलादित्यरूपो धर्मः बल अथवा आर्धातुकत्वं तु स्वतः वर्तते इति मन्ये अतः बलादित्यं स्थानोद्भावेन आगतं स्वतः सिद्धं तु आत्मने आर्धातुकत्वम् अर्धा च बलाद्यार्धातुकपरत्वात् दीर्घ प्राप्नोति प्राप्नोति निषेधान् न भवति न भवति स्थान्यवयवाल्वृत् उच्यते किल स्थान्यवयः तकारस्य संज्ञा नास्ति त्वा इति अवशिष्टं रूपं अतः तस्य उदाहरणं तत् स्थान्यवयवाल्वृत्तिधर्मनिमित्तके कार्ये कर्तव्यादेशो न स्थानिवतु इति स्थानिवद्भावनिषेधात् प्रदीव्या इत्यत्र आर्धातुकस्येड्वलादेः इत्यनेन इडागमो न भवति इति स्थान्यवयवाल् इत्युक्ते धिन्वन्ति इति धिन्वन्ति स्थान्यलिच्यस्य धिवि धातोः इदितोनं धातोः इति नुडागमे नुमागमे धिन् तकारः कुत्र कुत्र वा इत्यत्र भूत्वा इत्यादौ कुत्र गच्छति न गच्छति न गच्छति या इत्यस्य स्थानित्वेन शिष्यते किल भवति कुत्रचित्
श्रूयते तत्र भुजदात्वंगः भुजदात्वंगभूतो ककारः अतः धिन्वन्ति इत्यत्र धिन् धीवि धातोः इदितोनं धातोः इत्यनेन नुमागमे धिन्वु इति जाते लटि प्रथमपुरुष बहुवचने झिप्रत्यये धिन्वु झी इत्यवस्थायां झोऽन्तः प्रत्यावयवस्य झस्यन्तादेशः स्यादित्यनेन अन्तादेशे धिन्वु अन्ति इत्यवस्थायां धिन् विकृण्व्यो रच अनयोरकारो अन्तादेशः स्यात् उप्रत्ययस्य च विषये इत्यनेन धिन्वु इत्यत्र वकारस्य स्थाने अकारे धिना इति जाते उप्रत्यये धिना उ अन्ति इत्यवस्थायाम् इदानीम् अतोलोपः उप्रत्ययः अर्धधातुकः अतः अतोलोपद अर्धातुकोपदेशकाले दकारान्तं तस्याकारस्य लोपस्यादिच्चनेन धिना इत्यत्र नकारोत्तरवर्ति अकारस्य लोपे धिन् उ धिनु धिनु अन्ति इको एणचि इत्यनेन णादेशे धिन्वन्ति इति रूपम् अत्र स्थानी विधीयते अर्धधातुक उकारोपदेशकाले अकारान्तत्वं कथम् अनयोः अकारः स्यात् इति प्रथमम् उप्रत्ययश्च इति तदनन्तरम् उप्रत्ययोपदेशकाले अयम् अकारान्तः एवञ्च अतोलोप इत्यनेन अकार धिन्वन्ति इति रूपं तत्र उप्रत्ययः आर्धधातुकः यणादेशानन्तरं वकारः आगतः स्थानिवृत्ति आर्धधातुकत्वं स्वतो विद्यमानं वलादित्वम् एवञ्च उभयं गृहीत्वा आर्धधातुकस्य इड्वलादेः इत्यनेन इडागमः भवतु इति चेत् आदेशस्य स्थानीभूतो यो अल् उकारः तद्वृत्तिर्यो धर्मः आर्धधातुकत्वं तन्निमित्तकं यत् कार्यम् इडागमः तस्मिन् कर्तव्ये आदेशो न स्थानिवत् इत्यनेन स्थानिवद्भावनिषेधात् इडागमो न भवति प्रत्ययः उप्रत्ययस्य सद्विषये इति अकारस्यार्थं प्रत्ययस्य किल अर्धातुकत्वम् अकारस्य अर्धातुकत्वम् अकारः प्रत्ययो न भवति इदानीम् उदाहरणम् आयवालिच्यस्य प्रदीव्या इत्यत्र उदाहरणं स्थानी इत्यस्य रामाया इत्युदाहरणं स्थानी इति पदम् अदत्वा आदेश अल्वृत्तिधर्मनिमित्तके कार्ये कर्तव्ये आदेशो न स्थानिवतु इति चेत् रामाया इत्यत्र ङे स्थाने यादेशः कृतः तत्र अल्वृत्तिधर्मनिमित्तके किमपि नास्ति स्थानी इति नास्ति आदेशोपि नास्ति अल्वृत्तिधर्मनिमित्तके कार्ये कर्तव्ये इत्युक्ते अल् इत्युक्ते यकारः तद्वृत्तिधर्मः यञ्त्वं तन्निमित्तकं कार्यं सुपिचा इति सूत्रेण विधीयमानं यजादौ सुपरेतोऽङ्गस्य दीर्घस्यादित्यनेन दीर्घात्मकं कार्यं तस्मिन् कर्तव्ये न स्थानिवत् इति चेत् या इत्यस्य स्थानिवद्भावाभावे सुप्त्वाभावात् दीर्घो न स्यात् अतः स्थानी इति पदम् आवश्यकम् इति एतदुपरि इदानीं प्रश्नः इदानीं प्रश्नः कः इतः परं सूत्रे नास्ति अटे भाष्ये भाष्ये अन्ततो गत्वा
इदानीं भाष्ये अन्ततो गत्वा प्रश्नः कः इत्युक्ते अल्वृत्तिधर्मनिमित्तके कार्ये कर्तव्यादेशो न स्थानिवतु इत्युक्ते स्थान्यल्वृत्ति इति वा आदेश अल्वृत्तिधर्मनिमित्तकं वा इति प्रश्नः कृतः भाष्ये अन्ततो गत्वा सिद्धान्तः आदेश्यादेश इति चेत् सुप्तिं कृतदिष्टेषु उपसंख्यानम् आदेशल्विधिप्रतिषेध इति चेत् आदेशल्विधिप्रतिषेध इति चेत् कुर्वथपि वाम् गुणवृद्धिप्रतिषेधः इति प्रथमं स्थानिनि धर्मनिमित्तके धर्मनिमित्तके कार्ये कर्तव्यादेशो न स्थानिवतु इत्युक्ते कुर्वथपि वा इति त्रिषु स्थलेषु दोषः यदि आदेशिनि आदेशे च विद्यमानधर्मनिमित्तके कार्ये कर्तव्यादेशो न स्थानिवतु इति आदेश्यादेश इति चेत् सुप्तिं कृतति तिष्ठेषु उपसंख्यानम् इति द्वितीयं वार्तिकम् एताभ्यां वार्तिकाभ्यां किं कृतम् इति चेत् दोषाः उक्ताः नास्ति कुत इति तत्र कुर्वधपिबां गुणवृद्धिप्रतिषेधः इति प्रथम आदेश्यल्विधिप्रतिषेधे कुर्वधविधां कुर्वधपिबां गुणवृद्धिप्रतिषेधः इति तत्र प्रश्नः अयं युष्माभिः स्थानिवद्भावनिषेधः क्रियते सः स्थानिवद्भावनिषेधः कस्य ते स्थानिनि विद्यमानधर्मनिमित्तके कार्ये कर्तव्ये आदेशो न स्थानिवतु इति वा अथवा आदेशे आदेशल्वि अलिविद्यमानधर्मनिमित्तके कार्ये कर्तव्ये आदेशो न स्थानिवतु इति वा आहोस्यतु उभयत्र विद्यमानधर्मनिमित्तके कार्ये कर्तव्ये आदेशो न स्थानिवतु इति वा इति इति प्रश्नः कृतः तत्र समाधानतया यदि आदेश्यल्विधिप्रतिषेधः आदेश्यल्विधिप्रतिषेधः स्थानवद्भावनिषेधः इति चेत् कुर्वथपिब इत्येतेषु त्रिषु स्थलेषु दोषः इति तत्र कृञ्धातोः लोटि मध्यमपुरुषे एकवचने सिप् प्रत्यये क्रूसि इति स्थिते तनादिक्रमेभ्य उः तनादेः कृञश्च उप्रत्यये स्यादित्यनेन उप्रत्यये क्रूवु इति जाते सारधातुक अर्धधातुकयोः इत्यनेन गुणे कर् उ इति जाते अतवुत्सारधातुके उप्रत्ययान्तस्य कृञोकारस्य उकारस्यादित्यनेन उकारे कुर् उ कुरु इति रूपं कुरु कुरुसि इति स्थिते शेर्हि पिच्चा इत्यनेन हि आदेशे हे इत्यस्य हि इत्यस्य उतश्च प्रत्ययात् असंयोगोपधात् असंयोगबोध असंयोगोपधात् अत उत्सार्वधातुके उप्रत्ययान्तस्य कृञः अकारस्य उकारस्यात् सारधातुके ङिति इति ङिति च किमपि अस्ति उप्रत्ययान्तस्य कृञो अकारस्य उकारस्यात् उप्रत्ययस्य पुनः प्रत्यये परे इदम् इदानीं इदानीं कुर्रु उ इति जातं कुर्रु कुरु हेर् लाभः कुरु इति सिद्ध्यति इदानीं स्थानिभूतो यो अल् तद्वृत्तिधर्मनिमित्तके कार्ये कर्तव्ये आदेशो न स्थानिवतु इत्यर्थः इति वर्ण्यते अत्र कुरु इत्यत्र कुर् कुर् उ प्रश्नः कः कुर् उ इत्यवस्थायाम् उप्रत्ययन्निमित्तीकृत्य पुगन्तलघुपथस्य च पुगन्तस्य लघुपथस्याङ्गस्येको गुणः स्यात् इत्यनेन अर्धात् अर्धातुकयोः इत्यनेन गुणो भवतु इति प्रश्नः कृतः इत्युक्ते गुणः भविष्यति गुणः भवति गुणः प्राप्नोति कदा
स्थानी अल्वृत्ति धर्म निमित्त के कार्य कर्तव्य आदेशो न स्थानिवतु इत्यर्थे वर्णिते सति। अत्र स्थानी क्रू धातु स्थानी वृत्ति धर्म निमित्त के कार्य कर्तव्ये इत्युक्ते इदानीम् अस्माभिः पुगन्तलघुपदस्य इत्यनेन गुणः क्रियते। स्थान्यल् वृत्तिधर्म निमित्तके कार्ये कर्तव्यादेशो न स्थानिवतु इत्युक्ते स्थानिवद्भावनिषेधो नास्ति, स्थानिवद्भाव एव अस्ति। कथम् इति वा? स्थानिवत् स्थानिवद्भावस्य आवश्यकता का इत्युक्ते कुर्रु इत्यवस्थायां पुगन्तलघुपदस्य च इति गुणः प्राप्तः, गुणः वारणीयः। तत् समाधानतया उच्यते, तत् समाधाने तपरकरणं प्रत्याख्यातम्। इदं वार्तिकं प्रत्याख्यातं कुर्रु इत्यवस्थायां लघुपदगुणः प्राप्नोति कुरु न स्थानिवद्भावः अस्ति चेत् अयं दोषो न भवति। कथमित्युक्ते स्थानीकः क्रूधातु, तत्र क्रूधातौ तत्र स्थानिनि किमस्ति? अङ्गत्वमस्ति, साधनीयः। अनल्विधाविधिनिषेधः स्थानिवद्भावः आवश्यकता न। इदानीं किमुच्यते इत्युक्ते स्थानिवद्भावनिषेधः न भवति, स्थानिवद्भावः भवति चेत् स्थानिवद्भावेन किं भवति? अङ्गत्वमागच्छति, अङ्गत्वमागच्छति। अङ्गत्वमागच्छति चेत् अङ्गत्वप्रयुक्तं गुणः प्राप्नोति। तद्वारणं कर्तव्यं, तद्वारणं कर्तव्यं, कर्तव्यमिति आपत्तिः, आपत्तिः। कुरुवधपिबां गुणवृद्धिप्रतिषेधः, पृथक् वचनं वक्तव्यं। यदि स्थान्यल्वृत्तिधर्मनिमित्तके कार्ये कर्तव्यादेशो न स्थानिवतु इत्यर्थः वर्ण्यते। स्थानिवद्भावप्रसक्तिः का इत्युक्ते स्थानिवद्भावस्य प्रसक्तिः नास्ति। स्थानिवद्भावनिषेधः अत्र लभ्यते चेत् अङ्गत्वं नागच्छति। इदानीं कुरु अङ्गं भवति, इदानीं कुरु इत्यत्रापि अङ्गत्वं, कुर् इत्यत्रापि तद् अङ्गत्वम् आगच्छति स्थानिवद्भावेन। निषेद्धुं शक्यते वा इति प्राप्नोति न आवश्यकता अस्ति इति न उच्यते। यदि स्थानिवद्भावनिषेधः लभ्यते चेत् अयं दोषः वार्यते, स्थानिवद्भावनिषेधः न लभ्यते। स्थान्यवयवाल्वृत्तिधर्मनिमित्तके कार्ये कर्तव्ये आदेशो न स्थानिवतु इति। इदानीं प्रश्नः कः इत्युक्ते स्थानी क्रूधातुः तद्वृत्तिधर्मः अङ्गत्वं, तादृश अङ्गत्वम् अत्र कुर्रु इत्यत्र आगच्छति वा न वा इति चेत् स्थानिवद्भावेन अङ्गत्वम् आगच्छति, स्थानिवद्भावेन अङ्गत्वं। कस्मिन् पक्षे स्थान्यल्वृत्तिधर्मनिमित्तके निमित्तके कार्ये कर्तव्ये इति अल्दर्शनीयः खलु, तथा च स्थाने न तादृशपर्यन्तं गमनावसर एव नास्ति इति। स्थान्यल्वृत्तिधर्मनिमित्त निमित्तकार्य आश्रियमाणे प्रतिषेधः एव स्थाने स्थानिवद्भावेन गुणः प्राप्नोति। प्रश्नः कः इत्युक्ते स्थानिवद्भावनिषेधः सम्पादयितुं न शक्यते इति, न प्राप्नोति इति। अतः वार्तिकस्वरूपमेवम् अस्ति, आदेशिन्यल्याश्रियमाणे प्रतिषेधः, आदेशल्विधिप्रतिषेधे कुर्वधविवाङ्गुणवृद्धिप्रतिषेधः अदि अङ्गसंज्ञासमुदायधर्मः समुदायधर्मत्वात् साक्षात् आगच्छति। यदि अल्वृत्तिधर्मश्चेत् स्थानिवद्भावेन अङ्गत्वं नागच्छेत् अङ्गत्वाभावात् पुगन्तलघुपदस्य इत्यनेन गुणो न भवति इति वक्तुं शक्यते। तादृशी स्थितिः अत्र नास्ति इति कृत्वा स्थानिवद्भावेन गुणः प्राप्नोति इति वारणं कर्तव्यम् इति एको दोषः अस्मिन् पक्षे। एवं वध इति हनध
అసిదోషవారణం ఇచ్చితే తాదృశ అవసరో నాస్తి అత ఉత్సారధాతికే ఇది సూత్రేణ ఉత్తిత ప్రకరణం కృతం యది గుణాదికం ఇష్టం స్యాత్ తర్హి తపరకరణం న క్రియేత తపరకరణ తపరకరణేన జ్ఞాయతే పాణినేహ ఆచార్యస్య అత్ర గుణో న భవతి ఇతి అత వికారః న భవతి ఇతి అత ఉత్తు ఇతి కృతాత్ దిన ధాత అనువర్తతే ఇదని అగ్రే సూత్రే దళత్రయమస్తి తస్య సార్థక్యం వక్తవ్యం యస్య కస్యాపి ఇది వా అథవా ఆదేశః ఇచ్చస్య ఉచితం మమ తు తత్ర రాగోపి నాస్తి దేశోపి నాస్తి స్మాభి ఉచితే చేత ఉపరి గచ్చామి ప్రథమాతిక్రమణే మానాభావః ఇది స్థానివత్ ఇది పదం కిమర్థం ఇది చేత స్థానివత్ పదాభావే స్థానివత్ ఇది తేన తుల్యం క్రియా చేద్వతి ఇది వతిప్రచయన తద్ధితృపత్తాత్ తద్ధితశ్చాసరవిభక్తి ఇచ్చనేన అవ్యయత్వం ఇదానీం స్థానివత్ ఇది పదం మాస్తు వత్కరణం కిమర్థం స్థాన్యాదేశ అయ్యా అయ్యో అయ్యో యస్మాత్ సర్వ తద్ధితశ్చాసరవిభక్తి వత్తితి నాస్తి చేత్ స్థాన్యాదేశో నల్విధౌ ఇది సూత్రం స్యాత్ తర్హి స్థాన్యాదేశో నల్విధౌ ఇది సూత్రం స్యాత్ తర్హి కో దోషః ఇది అర్థః కః ఇత్యుక్తే తత్ర స్థాన్యాదేశో నల్విధౌ ఇతి ఉచ్యమానే అయం సంజ్ఞాధికారః వృద్ధిరాదై జదేంగుణః ఇత్యాదినా అతః అత్రాపి సంజ్ఞాప్రస్తావాత్ అత్రాపి సంజ్ఞా ఇత్యర్థః సిద్ధ్యతి ఇతి కృత్వా స్థానీ ఆదేశస్య సంజ్ఞా స్యాత్ ఇత్యర్థః స్యాత్ తథా సతి స్థానీ ఆదేశస్య సంజ్ఞా స్యాత్ అనల్విధౌ ఇతి చేత్ ఆంగోయమహనః ఇతి సూత్రం ఆంగః పరస్య హనధాతోః ఆత్మనేపదం భవతి ఇతి తస్య అర్థః ఏవంచ హన ఇతి ఆదేశస్య సంజ్ఞా ఆదేశః వధాదేశః ఏవంచ హనధాతోః విధీయమానం ఆత్మనేపదం వధేరేవ స్యాత్ హనః హన ఇత్యస్య కదాపి న స్యాత్ అతః స్థానీ ఆదే